कदाप्यहं कथयामि न परं भयं तिमिराज्जननि मे तथा त्वहं दर्शयामि न चिन्तामहं करोमि जननि ते त्वं सर्वं जानीषे जननि किम् त्वं सर्वं जानीषे जननि मे सम्मर्दे मां परित्यज प्रत्येतुमशक्यं गेहं जननि मे एतावत् मां दूरं प्रेषय यत् स्मर्तुं मां शक्यं त्वत्कृते किमियां दुष्टोऽस्मि जननि किमियां दुष्टः जननि मे
Thank you.